श्री शिवाय नमस्तुभ्यं। त्रिदलं त्रिगुणाकारं त्रिनेत्रमचत्रयायुधं त्रिजन्मपापसंहारमेकम् एकबिल्वं शिवार्पणम्। त्रिशाखै बिल्वपत्रच्छ हेच्छिद्रः कोमल्यशुभे शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्धयन्ति सर्वपापेभ्यो एकबिल्वं शिवार्पणम्। शालिग्रामशिलामेकां विप्राणां जातु अर्पयते सोमयज्ञमहापुण्यम् एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। लक्ष्म्यास्तनत उत्पन्नं महादेवस्य च प्रियम् बिल्ववृक्ष प्रच्छामि एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासं च कालभैरवपूजनम् प्रयागमाधवं दृष्ट्वा एकबिल्वं शिवार्पणम्। मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपेणे अग्रतः शिवरूपाय एकबिल्वं शिवार्पणम्। बिल्वाष्टकमिन्द्यं पुण्यं यः पठेच्छिवसन्निध्यो सर्वपापविनिर्मुक्तः शिवलोकमवायुः पुण्यात् इति बिल्वाष्टकं सम्पूर्णम्।